तामरप्रणतमौलिमणिप्रभाणा मुद्योत्कं दलितपापतमोवितानं सम्यक् प्रणम्य जिनपादयुगं युगादा वालम्बनं भवजले पततां जनानां यः संस्तुतः सकलवाङ्मयतत्त्वबोधा दुद्भूतबुद्धिपटुभिः सुरलोकनाथैः स्तोत्रैर्जगत्त्रितैश्चित्तहरैरुदारः स्तोष्यः किलाहमपि तं प्रथमं जिनेन्द्रं बुद्ध्या विनापि विबुधार्चितपादपीठ स्तोतुं समुदतमतिरविगतत्रपोऽहं बालं विहाय जलसंस्थितमिन्दुबिम्बमन्यः क इच्छति जनः सहसा ग्रहीतुं वक्तुं गुणान् गुणसमुद्रशशाङ्ककान्तान् कस्ते शमः सुरगुरुप्रतिमोऽपि बुद्ध्या कल्पान्तिकालपवनोदतनक्रचक्रं को वा तरीतुमलमम्बुनिधिं भुजाभ्यां सोऽहं तथापि तव भक्तिवशान्मुनीश कर्तुं स्तवं विगतशक्तिरपि प्रवर्तः प्रीत्यात्मवीर्यं विचार्य मृगो मृगेन्द्रं नाभेति किं निजशिशौ परिपालनार्थम् अल्पश्रुतं श्रुतवतां परिहासधाम त्वद्भक्तिरेव मुखरी कुरुते बलान्मां यत्को किल मधुमधुरं विरौति तच्चारुचाम्रकलिकानिकरैकहेतु त्वत्संस्तवेन भवसन्ततिसन्निबद्धं पापं क्षणातिशयमुपैति शरीरे भाजाम् आक्रान्तलोकमलिनीलमशेषमाशु सूर्यांशुभिन्नमिव शार्वर्मन्धकारं मत्वेति नाथ तव संस्त्वनं मयेदमारभ्यते तनुधियापि तव प्रभावा चेतो हरिष्यति सतां नलिनीदलेषु मुक्ता फलद्युतिमुपैति ननूदबिन्दुः आस्तां तव स्तनमस्तसमस्तदोषं त्वत्सङ्कथापि जगतां दुरितानि हन्ति दूरे सहस्रकिरणः कुरुते प्रभैव पद्माकरेषु जलजानि विकासभञ्जी नात्यद्भुतं भुवनभूषणभूतनाथ भूतैर्गुणैर्भुवि भवन्तमभीष्टुवन्तः तुल्या भवन्ति भवतो ननु तेन किं वा भूत्याश्रितं य इह नात्मसमं करोति दृष्ट्वा भवन्तमनिमेषविलोकनीयं नान्यत्र तोषमुपयाति जनस्य चक्षुः पीत्वा पयशशिखरद्युतिदुग्धसिन्धोषारं जलं जलनिधे रसितुं कैच्छेत् येषान्तरागरुचिर्भिः परमाणुभिः स्वं निर्मापितस्त्रिभुवनैकललामभूत तावन्तेव खलु ते अपयणव्यपृथ्व्यां यत्ते समानमपरं न हि रूपमस्ति वक्रं क्व ते सुरनरोरगनेत्रहारी निःशेषनिर्जितजगत्तीर्थयोपमानं बिम्बं कलङ्कमलिनं क्व निशाकरस्य यद्वासरे भवति पाण्डुपलाशकल्पं सम्पूर्णमण्डलशशाङ्ककलाकलापशुभ्रागुणास्त्रिभुवनं तव लङ्घयन्ति ये संसृतास्त्रिजगदीश्वरनाथमेकं कस्तान्निवारयति सञ्चरतो यथेष्टम् चित्रं किमत्र यदि ते त्रिदशाङ्गनाभिर्नीतं मनागपि मनो न विकारमार्गं कल्पान्त्यकालमरुताचलिताचलेन किं मन्दरादिशिखरं चलितं कदाचित् निर्धूमवर्तिरपवर्जिततैलपूरः कृत्स्नं जगत्त्रयमिदं प्रकटीकरोषि गम्यो न जातु मरुतां चलिताचलानां दीपोपरस्त्वमसि नाथ जगत्प्रकाश नास्तं कदाचिदुपयासि न राहुगम्य स्पष्टीकरोसि सहसा युगपज्जगन्ति नाम्भोदरोदर निरुध महाप्रभाव सूर्यातिशायि महिमासि मुनीन्द्रलोक नित्योदयं दलितमोहमहान्धकारं गम्यं न राहुवदनस्य न वारिदानां
विभ्राजते तव मुखाब्जमनल्पकान्ति विद्योतयज्जगदपूर्वे शशाङ्कबिम्बं किं शर्वरीषु शशिना हिन्विवश्विता वायुष्मन्मुखेन्दुदलितेषु तमस्तु न निष्पन्नशाली वनशालिनि जीवलोके कार्यं कियज्जलधरे जलभारणं ज्ञानं यथा त्वयि विभाति कृतावकाशं नेवं तथा हरिहरादिषु नायकेषु तेजः सफोन्मणिषु याति यथा महत्त्वं नैवं तु काचशकले किरणाकुले मन्ये वरं हरिहरादय एव द्रष्टा द्रष्टेषु येषु हृदयं तयितोष मे किं वीक्षितेन भवता भुवि येन नान्यः कश्चिन्मनोहरति नाथ भवान्तरेऽपि स्त्रीणां शतानि शतशो जनयन्ति पुत्रान्नान्या सुतं तदुपमं जननी प्रसूत सर्वादिशौ ददति भानि सहस्ररश्मि प्राचेव दिग्जनयति स्फुरदंशुजाल त्वामामनन्ति मुनः परमं पुमांसमादित्यवर्णममलं तमसः पुरस्तात् त्वामेव सम्यगुपलभ्य जयन्ति मृत् नान्यः शिवः शिवपदस्य मुनीन्द्रपन्था त्वां वयं विभुमचिन्त्यमसङ्ख्यमाद्यं ब्रह्माणमीश्वरमनन्तमनङ्गके योगीश्वरं विदितयोगमनेकमेकं ज्ञानस्वरूपममलं प्रवदन्ति सन् बुद्धस्त्वमेव विबुधार्चितबुद्धिबोधा त्वं शङ्करोषि भुवनत्रयशङ्करताधातासि धीर शिवमार्गविधिर्विधानात् व्यक्तं भगवन् पुरुषोत्तमोऽसि तुभ्यं नमस्ते भुवनार्तिहराय नाथ तुभ्यं नमः क्षितितलामलभूषण तुभ्यं नमस्ते जगतः परमेश्वराय तुभ्यं नमो जिनभवोदधिशोषणाय को विस्मयोऽत्र यदि नाम गुणैरशेषस्त्वं संसृतो निर्वकाशतया मुनीश दोषैरूपात् विविधाश्रयजाते स्वप्नान्तरेऽपि न कदाचिदपीक्षितोषि उच्चैर्शोकतरुसंसृतमुन्मयूख मा भाति रूपममलं भवतो नितान्त स्पष्टोल्लसत्किरणमस्ततमोवितानं बिम्बं रवेरिव पयोधर पार्श्ववर्त् सिंहासने मणिमयूखशिखा विचित्रे विभ्राजते तव वपु कनकावदातं बिम्बं द्वैदिलसदंशुलतावितानं तुङ्गोदरार्धशिवशिरसहस्ररश्मि कुन्दावदात चलचामरचारुशोभं विभ्राजते तव वपुकलधोतकान्तम् उद्धच्य शाङ्खशुचिनिर्झर वारिधारमुचस्तटं सुरगिरिव शातकोम्भं छत्रतयं तविभाति शशाङ्ककान्तमुच्चस्थितं स्थगितभानुकरप्रतापं मुक्ताफलप्रकरजालविवृद्धशोभं प्रख्यापयत्रिजगतः परमेश्वरत्वं गम्भीरताररवपूरितदिग्विभागस्त्रैलोक्यलोकशुभसङ्गमभूतिदक्ष सधर्मराज जयघोषणघोषकसङ्खे दुन्दुभिर्धनति ते यशश प्रवादि मंदार सुंदर नमेरु सुपारिजात संतानिकादि कुसुमोत्करवृष्टिरुद्धा गंधोद बिंदु शुभमंद मरुत्प्रपाता दिव्या दिव्यः पतति ते वचसां तीर्वा शुभत्प्रभावलय भूरि विभाविभोस्ते लोकत्रय धुतिमतां धुतिमाक्षिपन् प्रोद्योद्दिवाकर निरन्तर भूरि संख्या दीप्त्या जयत्यपि निशमपि सोम सौम्यम् स्वर्गापवर्ग गम मार्ग विमार्ग निष्ठः सधर्मतत्त्वकथनैकपटुस्त्रिलोक्यः दिव्यध्वनिर्भवति ते विशदार्ध सर्व भाषा स्वभाव परिणाम गुणैर्प्रयोज्य ओनिन्द्र हेम नव पंकज पुंज कांति पर्युल्लसन्नखमयूख शिखाभिरा पादोपदानि तव यत्र जिनेन्द्र दत्त पद्मानि तत्र विबुधा परिकल्पयन् इत्थं यथा तव विभूतिर्भुजिनेन्द्र धर्मोपदेशन विधौ न तथा परस्य यादृक् प्रभादिनकृतः प्रयतान्धिकारा तादृक्कुतो ग्रहगणस्य विकाशिनोऽपि शोतन्मदाविलविलोलकपोलमूल मतभ्रमद भ्रमरनाद विवृद्ध कोपम् एरावताव भमिमुद्यते मापतन्तं दृष्ट्वा भयं भवति नो
भवदाश्रितानां भिन्नेभ कुम्भगलदुज्ज्वलशोणिताक्तमुक्ताफलप्रकरभूषितभूमिभाग बद्धक्रमः क्रमगतं हरिणादिपोऽपि नाक्रामति क्रमयुगाचलसंसृतं ते कल्पान्तिकालपवनोद्वहीनकल्पं दावानलं ज्वलितमुज्ज्वलमुत्फुल्लिङ्गं विश्वं जिघस्तुमिव सम्मुखमापतन्त तन्नामकीर्तनजलं समयत्यशेषं रक्तेक्षणं समदकोकिलकण्ठनीलं क्रोधोद्धतं फणिनमुत्फणमापतन् आक्रामति क्रमयुगेन निरस्तशङ्कस्तन्नामनागदमनि हृदयस्य पुंस वल्गतुरङ्गगजगर्जित भीमनाद माजौ बलं बलवतामपभूपतीनाम् उद्धद्दिवाकर्मयूखशिखापविद्धं त्वत्कीर्तिनाथ तमिवाशुभिधामुपै कुन्ताग्रभिन्नगजशोणितवारिवाहा वेगावतारतरणातुरयोधभिः युद्धे जयं विजितदुर्जय जेयपक्षास्त्वत्पादपङ्कजवनाश्रेणो लभन्ते अम्भोनिधौ शुभितभीषणनक्रचक्रपाठीनपीठभयदोल्वणवाडवाग्न रङ्गतरङ्गशिखरस्थितयान् पात्रास्तासं विहाय भवतः समणात् भजन्ति उद्भूतभीषणजलोदरभारभुग्ना शोचां दशामुपगताश्च्युतजीविताय त्वत्पादपङ्कजरजोऽमृतदिग्धदेहामर्त्या भवन्ति मकरध्वजतुल्यरूपा आपादकण्ठमुरुशङ्खलवेष्टिताङ्गा गाढं बृहन्निगडकोटिनिगृष्टजङ्घा त्वन्नाममन्त्रमनिशं मनुजा स्मरन्तः सद्यः स्वयं विगतबन्धभया भवन्ति महतदीपेन्द्रमृगराजदवानलाहि सङ्ग्रामवारिधि महोदरबन्धनोऽथं तस्याशुनाशमुपयाति भयं वियेव यस्तावकं स्वममित्तिमानधीते स्तोत्रसदस्रतौजिनेन्द्रगुणैर्निबद्धां भक्त्या मया रुचिर्वर्णविचित्रपुष्प धत्ते जनो यैह कण्ठगतामजस्रं तं मानतुङ्गमविशा समुपैति तं मानतुङ्गमविशा समुपैति लक्ष्मी तं मानतुङ्गमविशा समुपैति लक्ष्मी।